संस्कृतदिवसस्य शुभाभिनन्दनम्। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। कदाचित् कालिन्दी तट विपिन संगीत करवो, मुदा वीरी नारी वदन कमला स्वाद मधुप, रमा शम्भुर्ब्रह्मारपति गणेशार्चित पदो, जगन्नाथ स्वामी नयन पथगामी भवतु मे। ओम श्रीमा अरविन्दाभ्यां नमः। अभिनन्दनं करोमि सर्वेषाम् अस्मिन् पवित्र दिवसे। अद्य अतीव पवित्र दिवस अस्ति। अस्माकं श्री अरविन्द विद्यालये दशमः संस्कृत दिवसः परिपालितः भवति। अयं दिवसः करोना प्रभावाय डिजिटल माध्यमेन पालितः भवति। अस्मिन् डिजिटल संस्कृत दिवसे ये विद्वांसः उपस्थिताः सन्ति, ये विद्वांसः समवेताः सन्ति, ते भवन्ति अस्य दिवसस्य मुख्यातिथिः राष्ट्रपति पुरस्कार प्राप्तः सीताराम वैदिक आदर्श संस्कृत महाविद्यालय कोलकाता स्थितस्य सहायक संस्कृत प्राध्यापकः डॉक्टर बुद्धेश्वर सरंगी महोदयः। अस्य दिवसस्य सम्मानितातिथिः अस्ति अस्य विद्यालयस्य अध्यक्ष तथा पदार्थ विज्ञानस्य अन्यनाम श्रीमान दीनबंधु सेनापति महोदयः। अस्य दिवसस्य मुख्य वक्ता तथा अस्माकं विद्यालयस्य उपाध्यक्षः तथा गणित विशारदः श्रीमान रघुनाथ सामन्तराय महोदयः। दिवसस्य संयोजक विद्यालयस्य विज्ञान शिक्षकः श्रीमान तापस कुमार बाबू महोदयः। तेषाम् अभिनन्दनं स्वागतम् अस्मिन् दिवसे। अन्ये छात्राः अपि सन्ति, तेषाम् अपि अभिनन्दनं स्वागतम् अस्मिन् संस्कृत दिवसे। पुनः अस्य कार्यक्रमस्य दर्शकानां, विद्यालयस्य छात्राणां छात्रीणां, विद्यालयस्य शिक्षकाणां शिक्षिकाणां, परिचालना समितेः सदस्यानां, विद्यालयस्य अन्य कर्मचारिणां, अभिभावकानां, सांबादिकबन्धूनां अभिनन्दनं स्वागतं करोमि अस्मिन् संस्कृतदिवसे। अयं संस्कृतदिवसः अतीव पवित्र दिवसः अस्ति, गंगावत् पवित्र अस्ति। अस्य दिवसस्य उद्देश्यमस्ति संस्कृतस्य प्रचाराय प्रसाराय लोकाभिमुखकरणाय। अयं दिवसः श्रावणपूर्णिमायां सर्वत्र परिपालितः भवति। तर्हि यद्यपि गंगा पवित्रा अस्ति, तर्हि संस्कृतमपि पवित्रम्। यद्यपि गंगा शुष्का भवति,
अशुष्का भविष्यति, संस्कृतमपि शुष्कं भवति भविष्यति, भारतमपि शुष्कं भविष्यति। अतः अहं कथयामि अस्याः भाषायाः वा संस्कृतस्य प्रसारार्थ लोकाभिमुखकरणार्थं सर्वत्र तथा सर्वेषु स्थानेषु प्रतिवर्षं नूनमेव संस्कृत दिवस पालनं कुर्यात्। अन्तिमे केवलम् इति कथयामि, वयं सर्वे मिलित्वा यद्यपि संस्कृतस्य प्रचारार्थं प्रसारार्थं कार्यं करिष्यामः, नूनमेव परवर्ती पर्याये इदं संस्कृतं वा इयं संस्कृतभाषा लौकिकभाषा, सहज भाषा, सरला भाषा नूनमेव भविष्यति इत्युक्त्वा अहम् अस्मिन् दिवसे संस्कृतं प्रति प्रणम्य विरमामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादाः। नमो नमः। सर्वेषां कृते अभिनन्दनम्। इदानीम् अहं वार्षिकविवरणीं पठामि। अद्य अतीवानन्दस्य दिवसः यत् अस्माकं विद्यालये पूर्ववर्षवत् दशमः संस्कृतदिवसः आयोजितः भवति। अस्माकं विद्यालये षष्ठीकक्षायाः आरभ्य दशमकक्षां यावत् छात्राः संस्कृतं पठन्ति। अस्माकं विभागपक्षतः बहवः कार्यक्रमाः भवन्ति, अतः मौखिकः, परियोजनाकार्यं, गद्यपठनं, पद्यपठनं, वर्गकार्यं, गल्पकथनं, श्लोकावृत्तिप्रतियोगिता, भाषणप्रतियोगिता इत्यादि कार्यक्रमाः समयानुसारम् अनुष्ठिताः भवन्ति। कक्षायां समयानुसारं संस्कृतनाटकं प्रदर्शनम् अपि भवति। विद्यालयस्य प्रार्थनासभायां प्रत्येकशनिवासरे संस्कृतभाषणं, श्लोकगायनं, संस्कृतचिन्तनं भवन्ति। अस्माकं विद्यालये संस्कृतस्य वातावरणम् उच्चकोटिनम् अस्ति। प्रायतः सर्वे छात्राः सर्वेषु कार्यक्रमेषु अंशग्रहणं कुर्वन्ति, संस्कृतेन वार्तालापं कुर्वन्ति। ऐषमः 2019-20 CBSE दशमपरीक्षायां 46 सर्वे संस्कृतछात्राः परीक्षायां श्रेष्ठान् अङ्कान् प्राप्य उत्तीर्णाः भवन्ति। अस्यां परीक्षायां संस्कृते विषये एकः छात्रः पाणिग्राही 70% अङ्कान् प्राप्य उत्तीर्णः भवति, यत् संस्कृतस्य तथा विद्यालयस्य कृते गौरवस्य विषयः अस्ति। वयं छात्राः अपि अतीव आनन्दिताः स्मः तथा संस्कृतस्य प्रचाराय प्रसाराय च कार्यं कुर्मः। हे विद्वांसः, विदुष्य संस्कृतं नैव कठिनं, सरलं रसपूर्वं पठनयोग्यं च अस्ति। आगच्छन्तु सर्वे मिलित्वा संस्कृतस्य प्रचाराय प्रसाराय च कार्याणि करिष्यामः। धन्यवादाः। संस्कृतं जयतु भारतम्। नमो नमः। मधुमयं संस्कृतं, मधुमयं संस्कृतं, मधुमयं संस्कृतं, रमणीयं संस्कृतं, मनोरमं संस्कृतं। संस्कृते पूर्णविज्ञानं व्याप्तं विविधज्ञानं, जीवनं करोति मधुमयं तदस्ति इदं संस्कृतं। संस्कृते नीतिशिक्षणं, भावास्ति विश्वबन्धुत्वं, ददाति सुसंस्कारं, संस्कृतियुक्तमेतत् संस्कृतं। संस्कृतस्य मन्त्रोच्चारणं दुःखस्य निवारणं, संस्कृतस्य वाक्यं करोति जीवनं शुद्धं। संस्कृतस्य पठनं, लेखनं, कथनं च प्रतिदिनं, जीवनं भवति मधुमयं, जगत् भवति मधुमयं। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। सुप्रभातं। सर्वेषां शुभाभिनन्दनं। ऑनरेबल चीफ गेस्ट Dr. Kutheswar Sarangi, Vice Principal Mr. R.N. Samantrai, Chief Coordinator Mr. T.K. Babu, and our respected Sanskrit teacher Dr. A. Devta. The school is feeling proud to have such a Sanskrit teacher so as Dr. A. Devta. His valuable guidance brought 100 out of 100 in class 10 Sanskrit CBSE exam. So special congrats to Devta sir for this encouragement result. So to the Department of Sanskrit sir, the school will be cooperating in all aspect of the Sanskrit. Whatever you will expect from us, we are going to provide you. Thanks for your achievement in class 10 exam.
and all the best for future. We'll expect more 100 in the coming year for you, sir. So one more important thing I want to tell you that congratulations to all the Sanskrit children on this 10th Sanskrit Divas. So thanks to whole Sanskrit department for organizing this digital. So you can say that Sanskrit Divas in spite of this COVID-19 situation. Thanks all. श्रीमा श्री अरविंद नमो नमो सर्वेशम कृते अभिनंदनम. I am here to speak few lines about the importance of Sanskrit language on the auspicious occasion of Sanskrit Divas, which is observed by Sanskrit department of our school. First of all, I would like to thank Dr. Ashutosh Dutta, HOD of Sanskrit department, for conducting such program digitally. Aham Brahmasmi. In English it means I am not separate from this entire universe. I am the universe itself and I am the Supreme One. This applies for every human being as soon as he or she sees the biggest picture. Such is the beauty and the wonder of the Sanskrit language. This beautiful language is not used in the name of religion to provide bloodshed. Let the language remain a language and not a cause for a disparity in the nation. This language is known to be one of the oldest languages in the world. Also, many languages find its roots in Sanskrit, including Hindi, Gujarati and Bengali. Furthermore, many also believe that the Latin language arose from Sanskrit language. This language is synonymous with the flow, spirituality and perfect grammar. Therefore, it has been proved that computer programming becomes easy using Sanskrit. Sanskrit personifies India's rich cultural heritage. Some of the most priceless advice, stories and folk tales, mantras are in Sanskrit. It has been believed that chanting slokas in Sanskrit removes the evil forces around us. Let us take a bright example. Recently, US President Sir Donald Trump arranged a Ved Path by Indian Pandit in White House premises to get rid of COVID-19 attack in the country. At last but not the least, my dear students, my dear friends, let us take an oath to spread the importance of this beautiful language throughout the world and make our nation proud of it. Jai to Sanskritam, Jai to Bharat. ॐ यं मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु. गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः. सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. मन्यः सुरसरस्वतीभण्डागारस्य रक्षकाः भारतीयसंस्कृतिप्रचारे दत्तप्राणाः भारत्याः योग्यतमदायादाः आध्यात्मिकचेतना विकासाय कृतोद्यमाः अरविन्दविद्यालयस्य अध्यक्षाः परिचालनासमिते सम्पादकाः सदस्याः सर्वे अध्यापकाः अध्यापिकाश्च परमश्रद्धेयाः छात्राः छात्राश्च जानन्ति भवन्तः
अरविंद विद्यालये प्रतिवर्षं संस्कृतदिवसस्य परिपालनं भवति। संस्कृतदिवसस्य परिपालनं नाम भारतीयसंस्कृतेः रक्षणं। भारतीयसंस्कृतेः रक्षणं नाम राष्ट्रस्य मानरक्षणं। भारतीयसंस्कृति संस्कृतभाषा अनयोः महान् सम्पर्कः अस्ति। संस्कृतभाषा साक्षात् मन्दाकिनी। इयं भाषा सदा सर्वदा मधुवर्षिणी फलदायिनी। आध्यात्मिकचेतनां यथा जागरयति तथा वस्तुवादस्य परमं रहस्यमपि उत्थापयति। एतदर्थं वैदिककालात् अद्यावधि अस्याः भाषायाः चर्चा चलति। भविष्यत्काले अपि अस्याः भाषायाः चर्चा भविष्यति। अस्माकं मित्रमणयः आशुतेश देवता महाभागाः धन्याः। ते तावत् संस्कृतमातुः योग्यतमदायादाः। अत्रैव विद्यालये उषित्वा छात्राणाम् उपकाराय, छात्राणां हृदये आध्यात्मिकचेतनां विकासाय, चरित्रनिर्माणाय, भविष्यति सम्यक् फललाभाय संस्कृतस्य यः मार्गः वर्तते तं मार्गम् अनुसृत्य एव तान् पाठयन्ति। संस्कृतभाषा अस्माकं भारतीयभाषाणां न केवलं जननी अपितु भारतीयभाषाणां पोषयित्री भवति। अनया मातृभाषया एव सर्वाः भाषाः समृद्धाः, व्यूढाः अपि च लोकोपकारिण्यः भवन्ति। अत्र केवलं भाषायाः माधुर्यं, वर्णगतमाधुर्यं, शब्दगतमाधुर्यम्, अर्थगतमाधुर्यम् अस्ति इति चिन्ता तु न करणीया। तादृशी शङ्का तु निष्फला एव। यतोहि इयं भाषा समृद्धा। अस्याः भाषायाः यत् विशालं भण्डागारं वर्तते तत्र वस्तुवादस्य यत् सुखं वर्तते तस्य सुखस्य कृते अपि नैकाः उपायाः विद्यन्ते। यदि वयं महत् आश्रमेण तेषां शास्त्राणाम् अध्ययनं करिष्यामः तर्हि अवश्यमेव अस्माकम् अभ्युन्नतिः स्यात्। इदानीं वयं सर्वे करुणातापतप्ताः, किन्तु अस्याः दुस्साध्य करुणायाः विनाशार्थमपि अस्माकं पूर्वसूरिभिः बहुमार्गः प्रदर्शितः। तत्र आयुर्वेदशास्त्रे यत् लिखितमस्ति केन उपायेन एव कफरोगस्य दूरीकरणं कर्तव्यं तद्यदि वयं पालयामः झटित्येव अस्याः भाषायाः महत्त्वं बुद्धुं पारयिष्यामः। मित्राणि, युद्धक्षेत्रे भवतु, अर्थनीतिक्षेत्रे भवतु, राजनीतिक्षेत्रे भवतु, सामान्यतया चरित्रनिर्माणे भवतु, सर्वत्रैव संस्कृतभाषायाः महत्त्वं वयं जानीमः। संस्कृतभाषा विश्वसंहतिरक्षणाय भाषा। संस्कृतभाषा सर्वेषां निरामयजीवनस्य भाषा। एतदर्थम् उच्चैः एव अस्माकं संस्कृतज्ञाः ऋषयः मुनयः वदन्ति सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। उच्चैः एव अस्माकं मोदिवर्यैः तस्मिन् दिवसे उक्तं यत्र विश्वं भवत्येकनिडम्, अर्थात् सम्पूर्ण विश्वं भवति अस्माकं निडम्, अस्माकं वासं। वयं सर्वे पृथिव्याः एव पुत्रकल्पाः। यजुर्वेदे पृथ्वीसूक्ते अथर्ववेदे एव स्पष्टतया तत्र उक्तमस्ति माता भूमि पुत्रोऽहं पृथिव्याः। अस्माकं पिता तु स एव परमेश्वरः, सर्वेषां पिता भवति। अत एव तादृशं चिन्तनं यदि अस्माकं मध्ये स्यात् अवश्यमेव अस्माकं चिन्तनं विश्वभ्रातृत्वं प्रति जायात्। विश्वभ्रातृत्वं प्रति यत् चिन्तनं जायात् तदेव अस्माकं हितकरं स्यात्। एतदर्थं विज्ञानस्य भवतु मार्गः, गणितस्य मार्गः भवतु, इतिहासस्य मार्गः भवतु, अर्थशास्त्रस्य मार्गः भवतु, अथवा राजनीतिशास्त्रस्य मार्गः भवतु। यत्र कुत्रापि भवन्तः प्रवेष्टुम् इच्छन्ति अवश्यमेव अस्माकं संस्कृतभण्डागारं पश्यन्तु। तत्र प्रकृतिसुरक्षायै यः उपदेशः प्रदत्तः यदि तम् उपदेशं जनाः परिपालयिष्यन्ति तर्हि प्रायशः अहम् अनुमिनोमि एतादृशी दुःस्थितिः, करुणातापदुःस्थितिः नागमिष्यति। अतः मन्याः
अस्माकं या प्रियभाषा मातृभाषा वर्तते तत्र यत् रहस्यं यत् औदार्यं यत् महत्त्वं वर्तते तस्य परिपोषणाय प्रचाराय प्रसाराय सदा सर्वदा वयं यत्नशीलाः भवेम चेत् अस्माकं भारतीयतायाः प्रमाणं सम्पूर्ण विश्वस्य संस्कृतस्य रक्षा नाम भारतस्य रक्षा भारतस्य रक्षा नाम विश्वस्य रक्षा एतदर्थं मनुस्मृतौ उक्तमस्ति यत् सर्वे मानवाः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः वयं सर्वेषां कृते प्रार्थनां कुर्मः सम्पूर्णं विश्वम् अस्माकं विश्वमस्माकं गृहसदृशम् एतदर्थं सर्वेषां मङ्गलेन वयं तावत् तृप्ताः मन्याः इयं भाषा समृद्धा भवति इयं भाषा महनीया भवति अस्याः भाषायाः या महती धारा वर्तते सा धारा तो सदा सर्वदा सर्वेषां जनानां कल्याणं करोति शिवं करोति भद्रं करोति एतदर्थम् आगच्छन्तु सर्वे मिलित्वा संस्कृतदिवसे एकीभूयः प्रतिज्ञां करिष्यामः यत् परस्य हिताय एव अस्माकं जन्म राष्ट्रस्य हिताय एव अस्माकं जन्म सर्वेषाम् आनन्देन वयम् आनन्दिताः भविष्यामः संस्कृतदिवसस्य इयमेव वार्ता भवति अस्माकम् इति उक्त्वा मम जिह्वाचालनम् अत्रैव अहं तावत् स्थापयामि पुनः मिलामः जयतु भारतं जयतु संस्कृतं वन्दे संस्कृतजननी सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् शान्तिः शान्तिः शान्तिः। श्रीमाता शरणं मम श्री अरविन्द शरणं मम नमो नमः। एषः अस्माकं 10मः संस्कृतदिवसः परन्तु अस्य संस्कृतदिवसः पालनं केवलम् एका नीतिः नास्ति अपि तु एषः दिवसः अस्माकं जीवनशैली भवति। एषः अस्माकं संस्कृत्या सह संयुक्तं कर्तुं सहायकः भवति। अद्य संस्कृतदिवसः निर्विघ्नं समापनः भवति अतः अहं भगवते धन्यवाद अर्पयामि। संस्कृतस्य उत्तरोत्तर विकासाय वयं जागृताः भविष्यामः तथा स्वजीवने अस्य संस्कृतस्य उपयोगं कर्तुं प्रयासः करिष्यामः। धन्यवादः। जयतु संस्कृतं जयतु भारत वन्दे मातरम्।